ಸೌಂದರ್ಯಲಹರಿಮೋತೈರ್ನವನಿ ರಾಗಂ ವಿಹಸತ ಕರಾಂ ತೇ ಕಾಂತಿ ಕಥಯ ಕಥೆಯ ಕಥ ಮುವಾಮ್ಯ ಭಜತು ಕಲೆಯ ಹಂತಕಮಲ ಯದಿ ಕ್ರೀಡಲ್ चरणतल लाक्षरस चरणतललाक्षरसक्षणम् समं देवि स्कन्दद्वीपवदनपीतं स्तनयुगम तवेदं नह खेदं हरतु सततं प्रस्नुतमुखं यदा लोक्या शंका कुलित हास हासजनकः स्वकुम्भौ हेरंबह परिम्रश्यती हस्तेन झडति ಅಮುಕ್ತೇ ವಕ್ಷೋಜಾವ ಮೃತರಸ ಮಾಣಿಕ್ಯಕುಪೌ ನಂದೇಹಸ್ಪಂದೋ ನಗಪಿ ಪಾಕೆ ಮನಿಸಿ ನಿಬಂತೌ ತೌದವಿ ದೂಸರಾವದಿ ರಿರದವದ ಕ್ರೌಂಚದಲನೌ ವಹನ್ತ್ಯ ಸ್ತಂಭೇರದನು कुम्भ प्रकृति भी ही मुक्तामणि भिरमलाम हारलतिकाम कुचाभोगो बिंबाद्धरं रुचिभिरं तह शबलिताम प्रतापव्यामिश्राम पुरदमयितुः कीर्ति मिवते तवस्तन्नम मन्ने धरणिधरक कन्ने रदयतः पयः पारावार परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशु रास्वाद्य तव यत् कवीनां प्रौढानामजनि कमनीयः कवयिता हरक्रोधज्वाला वलीढेन वली वपुषा गभीरेते नाभि सरसि कृतसङ्गो ಮನಸಿಜ ಸೌ ತಸ್ಮ್ದಲತನೇ ಧೂಮಲತಿ ಜನಸ್ತೇ ತವ ಜನೀರಿತಾಳಿ ತರಂಗಾಕೃತಿಶಿವೆ ಮಧ್ಯೆ ತವ ಯ सुधियाम, विमर्दा दन्योनम सुधियां विमर्दादन्योनं गतम तनूभूतं योम प्रविशदिव नाभिं कुहरिणीं स्थिरो लता कला कलावालं कुण्डं कुसुमशरतेजो रतेर लीला रतिर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनय नानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूतेर्नारीतिलकशनैकैस्तृटत्य इव चिरं ते मध्यस्य त्रुटिततटिनीति रतरुणा समावस्तास्तेमनो भवतु कुशलम शैलतनये कुचो सद्यह स्विद्यत तघटित कुर्पास भी दुरव कशंतो दो मूर्ले कनकल शाभव कलयता तवत्रातुं भंगादलमिति दलमिति वलग्नम तनुभुवा त्रिधानद्धम देवी त्रिवली ಲವಲಿ ವಲ್ಲಿರಿವ